प्रवेष्टुं शक्नुवन्ति। आरम्भं कुर्मः। अत्र पश्यन्तु भवन्तः प्रथमः प्रश्नः किमस्ति। प्रथमः प्रश्नः अस्ति, शिक्षकेण काव्यम् अत्यन्तं सावधानतया पाठितव्यम्। निम्नलिखितानां कथनानाम् आधारे समुचितविकल्पं चिनुत। भवन्तः प्रश्नमेकवारं नाम दृष्ट्वा एव ज्ञातवन्तः तत्र किं वदति। अत्र चत्वारः विकल्पाः सन्ति, चतुर्षु विकल्पेषु सम्यक् विकल्पः किम् अस्ति इति सः प्रश्नं करोति। शिक्षकः किं करोति, काव्यम् अत्यन्तं सावधानतया पठति एव। एकं यथा मेघदूतस्य प्रथमश्लोकः अस्ति अथवा सुभाषितानि सन्ति, सः किं करोति, अत्यन्तं सावधानतया पठति। पठनात् परं किं करोति, तदनुगुणम् अथवा कीदृशं पठनीयम् एतत् सर्वमेव अत्र प्रश्नं करोति। प्रथमविकल्पं पश्यन्तु, शिक्षकेण उचितलयेन सह उच्चैः पठितव्यं, सम्यक् अस्ति एव, एतत्तु आवश्यकम्। यदि शिक्षकः यदि शिक्षकस्य स्वरः यदि अत्यन्तं लघु भवति तेन बहु लाभः न भवति, अतः शिक्षकेन उचितलयेन सह उच्चैः पठनीयम्, एतत् सम्यक् अस्ति एव। शिक्षकेण कठिनशब्दानां प्रतिशब्दम् अर्थः प्रकाश्यताम्। शिक्षकस्य स्वरे तथा मुखे भावानाम् अभिव्यक्ति भवेत्, एतत् अपि सम्यक् अस्ति। पद्य अस्ति अथवा कविता अस्ति, अतः स्वरः पुनश्च यत् आगच्छति तत्र भाव अपि अभिव्यक्ति यथा भवेत् तथैव भवेत्। छात्राणां बोधार्थं शिक्षकेण प्रश्नः प्रष्टव्यः। छात्राणां यत्र यत्र संशयः भवति तत् संशयस्य निवारणार्थम् अपि किम् आवश्यकं, बोधनार्थमपि प्रश्नः अपि भवेत्। एतत् अस्माकम् आगच्छति खण्डान्वय पद्धत्यां, पद्धतीनां विषयेपि अस्माकं द्रष्टव्यमेव। अतः अयं विकल्पः अपि सम्यक् अस्ति एव, उच्चैः पठनीयं, स्वरेण सह एव नाम किं गीतं गानीयं, पुनश्च बोधनार्थं प्रश्नः प्रष्टव्यमेव। अतः अत्र पश्यामः विकल्पाः के सन्ति, केवलम् ए सि डि, ए सि तथा डि सत्यानि सन्ति। ए सि किम् अस्ति पश्यन्तु, ए वदति उच्चैः पठनीयं, सि वदति स्वरेण सह पठनीयं, डि वदति प्रश्नः प्रष्टव्यः, सम्यक् अस्ति। केवलम् ए बि डि सत्यानि सन्ति। बि किम् अस्ति पश्यन्तु, शिक्षकेण कठिनशब्दान् प्रतिशब्दम् अर्थः प्रकाश्यतम्। एतत् प्रत्येकशब्दं पश्यन्तु, कठिनशब्दानाम् अर्थं वक्तव्यं किन्तु प्रतिशब्दस्य अर्थः प्रकाशितम् एतत् अशुद्धं भवति, अतः बि विकल्पः न भवति। अतः बि यत्र यत्र अस्ति तत् पश्यन्तु, एतत् अशुद्धम्, एतदपि अशुद्धं, यतो बि विकल्पः अशुद्धम् अस्ति। केवलं सि तथा डि सत्यस्त, सि तु सम्यक् अस्ति एव, अत्र संशयः नास्ति, डि अपि सम्यक् अस्ति, किन्तु ए अपि सम्यक् अस्ति, अतः अत्र सम्यक् विकल्पः किं भवति, आप्शन् ए इति भवति एव, केवलम् ए सि तथा डि सत्यानि सन्ति इति। अग्रिमं प्रश्नं पश्यन्तु, चिन्तये भवन्तः सम्यक् रूपेण अवगच्छन्ति इति, यदि कस्यचित् संशयः भवति चेत् भवन्तः तत् कामेण्ट् बाक्स् मध्ये वदन्तु एव। यदि सत्रं सम्यक् अस्ति तर्हि मित्रैः साकमपि शेर् कर्तुम् अर्हन्ति। निम्नलिखिते कथनं पठित्वा, निम्नलिखितकथनं पठित्वा समुचितविकल्पं चिनुत। अधो ये कथनद्वयम् इत्युक्ते एकं कथनम् एतद् भवति, अन्यमेकं द्वितीयं कथनम् अनन्तरमेव अस्ति क्षणम्। एतत् कथनद्वयं पठित्वा एतेषु सम्यक् विकल्पः किम् अस्ति चिनोतु इति वदति। वस्तुतः काव्यं सशक्तभावानाम् आकस्मिकप्रवाहवेगः अस्ति। काव्येन तु न भाषायाः ज्ञानं विकासते न च संरचनात्मक अभ्यासं कार्यते। एते यत् उक्तिद्वयम् अस्ति, उक्तिषु नाम किमस्ति, किं वदति, न सम्यक् उक्तिः का अस्ति इति प्रश्नं करोति। वस्तुतः काव्यं सशक्तं भावानाम् आकस्मिकप्रवाहवेगः अस्ति। एतत् प्रश्नम् अवगच्छन्तु, काव्यं यदस्ति भावानाम् इत्युक्ते अस्माकं मनसि यद् भावम् आगच्छति तं भावमेव आकस्मिकः प्रवाहवेगः इत्युक्ते अनुक्षणमेव प्रवाहरूपेणैव प्रकटयति। यथा ये सामान्यधरणछात्राः भवन्ति ते किं कुर्वन्ति, केवलं लिखन्ति, गद्यरूपेण लिखन्ति, किन्तु ये खलु विद्वांसः सन्ति ते किं कुर्वन्ति नाम कवितारूपेण तदेव प्रकाशयन्ति। यतोहि कवितायाः भिन्नभिन्न अर्थं भवति, लघुशब्दे अपि तस्य प्रकाशनं कर्तुं शक्नुमः, तदपि पठनाय अपि आनन्दयुक्तः भवति। अतः प्रथमविकल्पः सम्यक् भवति एव। यदि भवन्तः अपि इच्छन्ति नाम स्वस्य भावनां प्रकटयितुं, कदाचित् छात्राः जनाः गीतरूपेण प्रकाशयन्ति, तेन अपि छात्राः बहु किमपि अध्ययनं कुर्वन्ति एव। द्वितीयविकल्पः किमस्ति, काव्येन न तु भाषायाः ज्ञानं विकासते, काव्यद्वारा भाषायाः ज्ञानं न विकासते न च संरचनात्मक अभ्यासः कार्यते। क्षणमेकम् एकवारं पुनः प्रश्नं विकल्पं पश्यन्तु, काव्येन भाषायाः ज्ञानं न विकास्यते, एतत् अस्यत्वं भवति, काव्यद्वारा भाषाज्ञानं वर्धते एव, अतः अयं विकल्पः शुद्धं भवति। पश्यन्तु अत्र अधोलिखितेषु किं सम्यक् उत्तरं भवति, ए तथा बि सत्यस्त न, यतोहि ए सम्यक् अस्ति, बि असम्यक् अस्ति, अतः अयं विकल्पः नास्ति। ए सत्यं, बि असत्यम् अस्ति, एतत् सम्यक् अस्ति।
एतथा बी उभय असत्यस्त एतद् अशुद्धं भवति। केवलं बी सत्यमस्ति अथवा ए असत्यमस्ति। बी यत्र यत्र आगच्छति शुद्धम् इत्तत् सर्वम् अशुद्धम् अस्ति। यतो हि बी मध्ये किं वदति, काव्येन भाषया ज्ञानं न विकास्यति इति वदति, किन्तु काव्यद्वारा भाषा ज्ञानं वर्धनं भवति। अतः सम्यक् विकल्प किम् अस्ति, ए द्वितीय विकल्प, केवलं ए सत्यमस्ति तथा च बी असत्यं भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। निम्नलिखितेषु किं काव्यस्य अनिवार्य अवयवः नास्ति? काव्यस्य अनिवार्य अङ्गः नास्ति। अवयवः इत्युक्ते अङ्गः इति अवगच्छतु एव। शरीर अवयवः इत्युक्ते शरीरस्य अङ्गानि। विद्यालय अवयवः इत्युक्ते विद्यालयस्य ये खलु पार्ट्स् भवन्ति। सुन्दरभावः तथा कल्पना सम्यक् अस्ति। लयात्मकभाषा अथवा छन्दः अयमपि सम्यक् अस्ति। अलङ्काराणां प्रयोगः अयमपि सम्यक् भवति, यतोहि काव्येषु एव अलङ्कारः दृश्यते, न तु अन्यत्र दृश्यते। अतः अयं विकल्पमेव सम्यक् अस्ति। व्याकरणस्य संरचना एतद् अशुद्धं भवति। व्याकरणसंरचना कुत्र भवति? गद्ये एव भवति। अतः अयं विकल्पं किं भवति? अशुद्धं भवति। अतः यदि विकल्पदृष्ट्या पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? सम्यक् उत्तरम् आप्शन् डी अस्ति। यतोहि सुन्दरभावः तथा कल्पना तु काव्ये भवति, लयात्मकभाषा पुनश्च छन्दः अपि तत्र भवति, अलङ्काराणाम् अपि प्रयोगः भवति। अतः सम्यक् विकल्पः अत्र किं भवति? व्याकरणात्मकसंरचनात्मकः इति। व्याकरणस्य काव्यमध्ये आवश्यकता न भवति एव। परवर्ती प्रश्नं पश्यन्तु। निम्नलिखितेषु किं कथनम् असत्यम् अस्ति? असत्यं कथनं किम् अस्ति एतत् पश्यन्तु एव। ध्वनिविज्ञानस्य सम्बन्धः भाषायाः ध्वनिप्रतिमानी अस्ति। ध्वनिविज्ञानस्य सम्बन्धः केन सह अस्ति? न ध्वनिप्रतिमानी सह अस्ति। अथवा अशुद्धता, अशुद्धस्वरः, संयुक्तस्वरः कथ्यन्ते। एतत्तु किमस्ति, दृष्ट्वा भवन्तः वक्तुं शक्नुवन्ति तत्र शुद्धम् उत्तरं किं भवितुम् अर्हति इति। अशुद्धस्वरः संयुक्तः वा? पञ्चस्वरः सन्ति याः विंशति ध्वनिनम् उत्पादयन्ति। आङ्ग्लभाषायां चत्वारः नासिक्याः सन्ति। एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। पश्यन्तु, ध्वनिविज्ञानस्य सम्बन्धः भाषया ध्वनिप्रतिमानी अस्ति एव, सम्यक् अस्ति। ध्वनिविज्ञानं भाषायाः ध्वनि इत्युक्ते उच्चारणविषये सम्पर्कितः नास्ति वा? भवति, यतः अयं विकल्पः शुद्धमस्ति। अशुद्धः स्वरः, संयुक्तस्वरः, स्वयुक्ते ये स्वरः सन्ति ते अपि युक्ताक्षराः सन्ति। पञ्चस्वरः सन्ति यः विंशति ध्वनीन् उत्पादयन्ति इत्युक्ते पश्यन्तु, यथा वर्णानाम् उच्चारणविषये अत्र वदति एव। परवर्ती अस्ति किम्, आङ्ग्लभाषायां चत्वारः नासिक्यवर्णाः सन्ति, ए ई ऐ ओ यु, एतत् किम् अस्ति, स्वरवर्णाः सन्ति अत्र। अतः सम्यक् विकल्पः अत्र किं भवति? चतुर्थविकल्पः एव, आङ्ग्लभाषायां चत्वारः नासिक्याः सन्ति इति। अग्रिमं प्रश्नं प्रति गच्छामः। संस्कृतभाषा पाठयन् शिक्षकः अपेक्षां न करोति, यतः छात्रः विद्यालये, कक्षायां, गृहे, समाजे च स्वविचारान् संस्कृतभाषायां प्रकटयेत्। प्रश्नमेकवारं पुनश्च अवगच्छतु। संस्कृतभाषां पाठयन् शिक्षकः अपेक्षां न करोति। अपेक्षाम् इति स्थाने मन्ये उपेक्षा इति भवेत्। विद्यालये, कक्षायां, गृहे, समाजे वा स्वविचारान् संस्कृतभाषायां प्रकटनार्थं, नाम अत्र प्रश्नं करोति शिक्षकः किमर्थम् एव संस्कृतं पाठयितुम् इच्छति इति। संस्कृतभाषामाध्यमेन सरलकथनानि कुर्यात्, समुचितविरामचिह्नानां शुद्धाक्षराणां प्रयोगं कृत्वा संस्कृतभाषां पठनीयं सङ्गतिपूर्णां च लिखेत्। पुनश्च सम्बोधनानां, प्रार्थनानाम्, अभिवादन आदीनां च उत्तमं संस्कृतभाषायां दद्यात्। अत्र प्रश्नं करोति, संस्कृतम् एकः शिक्षकः अपेक्षां न करोति इत्युक्ते पाठनं, नाम अत्र प्रश्नं करोति शिक्षकः संस्कृतभाषां पाठयन् इत्युक्ते पाठितवान्, इदानीं सः कुत्र अपेक्षां न करोति? अपेक्षाम् इत्युक्ते सः एतेषु अधविकल्पेषु किं कार्यं न करोति चेत् छात्रः अपि तस्य उपेक्षां न करोति इत्युक्ते विद्यालये, कक्षायां, गृहे, समाजे स्वविचारान् संस्कृतभाषां प्रकटयतु अथवा न प्रकटयतु, तत्र तस्य लक्ष्यं न भवति। किन्तु तस्य लक्ष्यं भवति सरलसंस्कृतेन छात्राः संस्कृत सम्भाषणं कुर्वन्तु, समुचितविरामचिह्नानां शुद्ध अक्षराणां प्रयोगं संस्कृतभाषया कुर्वन्तु, पुनश्च सम्बोधनानां, प्रार्थनानाम्, अभिवादन इत्यादीनां संस्कृतभाषायां स उत्तरं भवतु, एतत् सर्वं तस्य लक्ष्यं भवति एव। अस्तु, परवर्तिप्रश्नं पश्यन्तु। षष्ठप्रश्न, भारतवर्षे भाषारूपे आङ्ग्लभाषायाः सन्दर्भे किं कथनं निम्नलिखितेषु असत्यम् अस्ति? अत्यन्तमहत्त्वपूर्णप्रश्नः भवति एव। त्रिषष्टि अधिक नवदशतमवर्षे संसदे अधिनियम्य आङ्ग्लभाषा भारतवर्षस्य सहराजभाषा इति घोषिता, सम्यक् अस्ति एव। तस्मिन् समये सहायकराजभाषा अभवत् एव।
प्रारंभीय भारतीय संविधाने त्रिंशदधिक चत्वारिंशत् त्रिशतम् इति अनुच्छेदे आंग्लभाषा राजभाषा इति घोषिता आसीत्। राजभाषा इत्युक्ते सायिक राजभाषा एव। परवर्ती समये पञ्चदश वर्षाणि यावत् आंग्लभाषायाः भारतवर्षस्य सर्वेषां कार्यालय प्रयोजनानां कृते प्रयोगः स्यात् इति भारतीय संविधानं स्वीकृतं। प्रारंभिक पञ्चदश वर्षाणि एवं तु वयं स्वीकृतवन्तः आसन्। राजभाषा संशोधन अधिनियम 1967 इत्युक्ते सप्तषष्टि अधिक नवदशतम वर्षे आंग्लभाषा संविधानस्य अष्टम्यां सूच्यां सम्मिलिता कृता। एतत् अशुद्धं भवति एव। किं कथनम् असत्यम् इति पृच्छति, एतत् अशुद्धम् असत्यं भवति। एतावत् पर्यन्तं वयं किं नाम अष्टम्यां अनुसूच्यां अन्याः भाषाः सन्ति एव, तत्र ओडिया, वङ्गाली, असमिया, तेलुगु, उर्दू, डोग्री, एताः भाषाः सन्ति एव, किन्तु अत्र आङ्ग्लभाषा नास्ति। अस्माकम् अष्टम्यां अनुसूच्यां यदि भवन्तः पश्यन्ति चेत् तत्र द्वाविंशतिभाषा एव सन्ति। तत्र द्वाविंशतिभाषासु संस्कृतभाषा नास्ति। द्वाविंशतिभाषाणां विषये कुत्र उल्लिखिता अस्ति इत्युक्ते अनुच्छेदस्य अष्टम अनुच्छेदे। परवर्ती प्रश्नः अस्ति, निम्नलिखितानि कथनानि पठत, अथ चत्वारि कथनानि सन्ति, तानि चत्वारि कथनानि भवन्तः पठन्तु, सम्यक् उत्तरं वदति वदति। आङ्ग्लभाषा कौशलवर्धकविषये अस्ति, अतः आङ्ग्लभाषा अध्ययनं भाषणस्य लेखनस्य च सरलतममार्गः अस्ति। आङ्ग्लभाषाद्वारा अस्माकं कौशलस्य वर्धनं भवति, कौशलवर्धनात्मकः एकः विषयः अस्ति, अतः आङ्ग्लभाषायाः अध्ययनं पुनश्च भाषणस्य लेखनस्य च सरलमार्गः अस्ति। सम्यक् अस्ति वा? क्षम्यताम्, अत्र काचिदेव टेक्निकल् समस्या भवति, यतः तं प्रश्नः अपि गतः एव। अग्रे कश्चित् शिक्षकः तस्य प्रश्नमेव, तं प्रश्नम् अहम् अग्रिम वीडियो मध्ये स्थापयामि। कश्चित् शिक्षकः श्यामपट्टे लिखति, स पत्रं लिखति, बालकाः फुट्बाल् क्रीडन्ति, राम स्वपेति, तदा शिक्षकः व्याख्यां करोति यत् क्रियायाः प्रयोगं कृत्वा प्रयोगं कर्तॄणाम् अन्वितिः भवति, यथा दत्त उदाहरणेषु दृश्यते। शिक्षकः व्याकरणम् अध्यापनस्य का विधिः प्रयुज्यते इति अत्र पश्यन्तु किं वदति। एकः शिक्षकः अस्ति, एकं वाक्यं लिखति इति एकं क्रियापदं लिखति, अनन्तरं लिखतिं व्यवहृत्य स वाक्यं लिखति, स पत्रं लिखति, अनन्तरं पुनश्च अन्येकं क्रियापदं व्यवहृत्य स फुट्बाल् क्रीडते, फुट्बाल् क्रीडन्ति, अथवा बालकाः फुट्बाल् क्रीडन्ति, रामः सुप्यति, एवं प्रकारेण सः क्रियापदानि व्यवहृत्य एव, अर्थात् क्रियापदानां प्रयोगेण कर्तॄणाम् अन्विति करोति, अन्विति इति व्याख्यां करोति, कर्ता किं करोति तदेव दर्शयति। एतादृशी व्याकरणपाठनविधिः किम् उच्यते इति प्रश्नं करोति। अधिष्ठापनविधिः, निगमनविधिः, प्रत्यक्षविधिः, निर्माणात्मकविधिः इति पश्यामः चेत् तत्र सम्यक् विकल्पः भवति एव। प्रथमविकल्पः एव अधिष्ठानविधिः इति, इत्युक्ते अधिष्ठान इत्युक्ते आगमनविधिः, यद् वयं वदामः किल अन्यभाषया अथवा अन्यमातृभाषासु व्यवहारं भवति आगमनविधिः इति, सा आगमनविद्या एव अपरनाम अस्ति अधिष्ठापनविधिः इति। अस्तु, परवर्तिप्रश्नं प्रति गच्छामः। अत्र किं भवति, प्रारम्भिकसमये तत्र उदाहरणम् आगच्छति, लिखति इति उदाहरणम् आगच्छति, बालकाः फुट्बाल् क्रीडन्ति इति उदाहरणम् अस्ति, उदाहरणात् परं स एव तत्र सूत्रं प्रति गच्छति, अतः सम्यक् विकल्पः ए एव भवति विकल्प ए। परवर्तिविषये अस्ति, हास्येन विना कक्ष्य अति निरसं स्थानम् अस्ति, मन्दं मन्दं हास्यं पाठने सहायकम् अस्ति, अनेन कथनेन किं सङ्केतिकम् अस्ति, अध्यापकस्य छात्रान् विनियोगगुणः, अध्यापनविधिः, कक्षपरिवेशः, बालकस्य प्रकृतेः ज्ञानं। नाम हास्यम् इति कस्य कारणं भवति, हसित्वा पठति हसति कः, छात्रः भवति, अतः तत्र समीचितविकल्पः किं भवति, छात्र अध्यापकस्य छात्रान् विनियोगगुणः, हसति चेत् उभयोः मध्ये क्रियाकलापः चलति, अन्यथा शिक्षकः केवलं हास्यकणिका भवति अनन्तरं छात्रः हसति एवं तु नास्ति एव। तत्र किं भवति, अध्यापकः यः अस्ति सः छात्रान् नीत्वा एव पाठयति, तत्र तादृशानि उदाहरणानि स्थापयति, छात्रः अपि तादृशान् प्रश्नान् पृच्छति, येन किं भवति, कक्षा सम्पूर्णरसयुक्तं भवति, अतः तत्र सम्यक् विकल्पः किम् अस्ति, अध्यापकः छात्रान् विनियोगं कृत्वा एव पाठयति। परवर्तिप्रश्नः अस्ति, अध्यापने ध्वनियन्त्रस्य प्रयोगविषये निम्नलिखितेषु किं कथनं सत्यम् अस्ति, सत्यं नास्ति, विषयवस्तु समीचीनतरं बोधाय एतत् सहायकः अस्ति, एतद् वर्तनज्ञान उच्चारणज्ञाने च सहायको अस्ति, एतत् आङ्ग्लभाषा माध्यमस्य कक्षायै सृष्टुकार्यं करोति, पठनकौशलप्रापणे एतत् आत्मविश्वासं प्रददाति।
सम्यक् विकल्पत्र किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। अध्यापने ध्वनियन्त्रस्य प्रयोगः निम्नलिखितेषु किं सत्यं नास्ति। विषयवस्तु समीचीनस्तर बोधयेत् सहायक अस्ति, एतत् असमीचीनं भवति। ध्वनियन्त्रं पश्यन्तु, विषयवस्तुं बोधयितुं कदापि सहायक न भवति। हाँ, यदि भाषा अथवा वर्णमाला इत्यादि पाठयितुं ध्वनियन्त्रस्य आवश्यकता भवति एव, किन्तु ध्वनियन्त्रस्य प्रयोगः किं विषयवस्तु बोधनार्थम् आवश्यकता एव न भवति। तत् सम्यक् विकल्पः प्रथम विकल्पः एव भवति। परवर्ति प्रश्नमस्ति, पश्यन्तु एकादश प्रश्नः। काचित् अध्यापिका स्वकक्षां चतुर्णां समूहेषु विभाजयति तथा च छात्री पठिते पाठ्यविषये पादविवादं कारयति। भाषाशिक्षणस्य अयं कीदृशक्रियाविधिः अस्ति? परिमाण निगमनक्रियाविधिः, सम्पर्कात्मकक्रियाविधिः, निवेशप्रतिक्रिया, परिमाणप्रतिक्रिया। सम्यक् उत्तरं किं भवति अत्र वक्तुं शक्नुवन्ति एव। अध्यापिका स्वकक्षां चतुर्णां समूहेषु विभाजयति। परिणामः इत्युक्ते निगमनं, पुनश्च क्रियाविधिः, सम्पर्कात्मकक्रियाविधिः, निवेशप्रतिक्रिया, परिमाणप्रतिक्रिया। पश्यन्तु अत्र किं प्रश्नं पृच्छति, एकवारम् अवगच्छति चेत् उत्तरं सम्यक् रूपेण स्वयमेव वक्तुम् अर्हति एव। अत्र प्रश्नं करोति एव, अध्यापिका कक्षायाः छात्रान् चतुर्षु समूहेषु विभाजयति इति एकः विषयः अस्ति। अनन्तरं तत् किं वदति, वादविवादमेव कारयति, छात्रेषु एव वादविवादं, प्रतियोगिता इत्यादिकं कारयति। एतत् किम् अस्ति चेत् एतत् किम् अस्ति, क्रियाविधिः इति अस्ति, इत्युक्ते औट्पुट् एक्टिविटि भवति एव। अत्र छात्रः क्रियाशीलः भवति, तत्र सः क्रीडित्वा पठति, अतः सम्यक् विकल्पः औट्पुट् क्रियेटिविटि एव भवति। निवेशप्रतिक्रिया नास्ति, परिणामप्रतिक्रिया अपि न भवति, सम्पर्कात्मकक्रियाविधिः अपि न भवति। सम्यक् विकल्पः भवति चेत् औट्पुट् एक्टिविटि इति भवति एव, इत्युक्ते छात्राः क्रियाशीलाः भवन्ति, स्वयमेव क्रियाशीलाः भवन्ति तत्र। परवर्तिप्रश्नः अस्ति, निम्नलिखितेषु किं कथनं सत्यं नास्ति। प्रथमभाषायाः द्वितीयभाषायां सहयोगात्मकप्रभावः भवति। प्रथमभाषा द्वितीयभाषायाः शिक्षणं बाधते। पठनकौशलम् एकस्य भाषायाः द्वितीयं भाषां परिवर्तनीयम् अस्ति। दत्तावसराः च छात्रं बह्व्यभाषा शिक्षितुं समर्थाः सन्ति। असत्यमिति पृच्छति, अतः अयं विकल्पः शुद्धं भवति। यतोहि अवकाशेषु नूतना भाषा वयं ज्ञातुं पारयामहेव। पूर्वविकल्पं पश्यतु, सी विकल्प, पठनकौशलम् एकस्य भाषायाः द्वितीयभाषां परिवर्तनीयम् अस्ति। पठनद्वारा एकस्याः भाषायाः द्वितीयां भाषां परिवर्तनीयम् अस्ति। एकभाषातः अन्यभाषां पठित्वा वयं नूतनभाषां ज्ञातुं शक्नुमः, सम्यक् अस्ति एव। प्रथमभाषा द्वितीयभाषा शिक्षणे बाधते, अयं विकल्पः शुद्धं भवति। प्रथमभाषायाः, यतोहि पश्यन्तु अहम् इदानीं संस्कृतेन पाठयामि, किं वा ओडियाभाषायां ये पठन्ति तेषां कृते किं बाधिता भवन्ति वा? ते केवलम् ओडियाम् अवगच्छन्ति, तेषां कृते बाधिता भवति वा? न, ते तु लघु लघु सन्ने सन्ने अपि नूतनभाषां शिक्षयन्ति एव, अतः द्वितीयविकल्पम् अशुद्धं भवति। प्रथमभाषायाः द्वितीयभाषायां सहयोगात्मकप्रभावः अस्ति। प्रथमभाषा द्वितीयभाषा मध्ये सहयोगात्मक एव प्रभावः अस्ति, अतः सम्यक् विकल्पः किं भवति, द्वितीयविकल्पः एव। अन्यविकल्पाः सम्यक् सन्ति, एतदेव असम्यक् अस्ति अथवा असत्यम् अस्ति। मातृभाषा आधारित बहुभाषीयता अस्ति। मातृभाषा आधारित बहुभाषीयता अस्ति। वस्तुनिष्ठविषयाणां मातृभाषामाध्यमेन अवगमनं, छात्रा तेषां मातृभाषया प्रारभ्यति यथा बहिर्भाषा योजनीया, योजयिष्यन्ति अथवा नियोजयिष्यन्ति अथवा संयोजयिष्यन्ति, अथवा छात्रा प्रान्तीयभाषामाध्यमेन एव बहिर्भाषा शिक्षन्ति, अथवा वैदेशिकी भाषामाध्यमेन भाषाणां छात्रः प्रान्तीयभाषामाध्यमेन बहिर्भाषा शिक्षन्ति, तदपि सम्यक् भवति। यतोहि यथा मम मातृभाषा ओडिया अस्ति, ओडियाभाषायाः व्यवहारम् अधिक ओडियाभाषायाः अधिकाधिकशब्दान् व्यवहारं कृत्वा अहं संस्कृतभाषां शिक्षाग्रहणं करोमि, हिन्दीभाषां जानामि, अतः एतदपि सम्यक् अस्ति। वैदेशिकभाषामाध्यमेन भाषाणां शिक्षणं, वैदेशिकभाषामाध्यमेन अपि वयं भाषा शिक्षाग्रहणं कर्तुं शक्नुमः एव, सम्यक् अस्ति। तर्हि मातृभाषा आधारित बहुभाषीयता अस्ति, इत्युक्ते सम्यक् अत्र किं भवति न विकल्पः यदि पश्यामः चेत् तत्र सम्यक् विकल्पः भवति। मातृभाषा आधारित बहुभाषीयता किम् अस्ति, छात्रा मातृभाषा आरम्भं कुर्वन्ति, एतत् सम्यक् अस्ति। अनन्तरं बहिर्भाषा तत्र संयोजनं भवति एव, सम्यक् एतत् एव भवति। यदि पश्यन्तु वस्तुनिष्ठविषयाणां मातृभाषामाध्यमेन अवगमनं, यत् पश्यन्तु यथा वस्तुनिष्ठ इत्युक्ते चत्वारविकल्पयुक्ताः प्रश्नाः सन्ति, तादृशान् प्रश्नान् वयं स्थापयामः, तेन वयं मातृभाषामाध्यमेन
बोधनम कारयाम तेन किं तस्य नूतन भाषा ज्ञानवर्धनम भवति वा न। छात्रा प्रांतीय भाषा माध्यमेन बहिर्भाषा शिक्षन्ति संपूर्ण प्रांतीय भाषा व्यवहारं कृत्वा हा तत्रत्य शब्दान् व्यवहारं कृत्वा शिक्षा ग्रहणं कर्तुं शक्नुवन्ति एव किन्तु संपूर्ण रूपेण प्रांतीय भाषा माध्यमेन एव बहिर्भाषा शिक्षणं न भविष्यति। यदि प्रांतीय भाषा व्यवहारं कृत्वा नूतन भाषा शिक्षा ग्रहणं करोति अथवा शिक्षति तत्र प्रांतीय भाषा अधिकं महत्त्वम् आगमिष्यति। प्रांतीय भाषा व्यवहारं कृत्वा वक्तुं शक्नोति किन्तु प्रांतीय भाषा द्वारा एव प्राप्यते इति अशुद्धमेव। वैदेशिक भाषा माध्यमेन भाषाणां शिक्षणं वैदेशिक भाषा व्यवहारं कृत्वा नूतन भाषा शिक्षणं यदि समान भवति चेत् सम्यक् भवति अन्यथा सम्यक् भवति। तत्र सम्यक् विकल्पः छात्रा मातृभाषा माध्यमेन ज्ञानार्थ आरम्भः भवति अनन्तरमेव नूतन भाषा तत्र योजनं भवति एव। बोधगम्य निवेशः भाषा सम्पर्कस्य प्राथमिक अवस्थायं कर्तव्यम् अस्मिन् कथने निम्नलिखितेषु समावेशः नास्ति। बोधगम्यः निवेशः अर्थात् एकं विषयं छात्राणां बोधगम्य निमित्तं प्राथमिक अवस्थायां किं कर्तव्यं पाठ्यपुस्तकं इत्युक्ते पाठ्यक्रमं पाठयितुं निर्धारितपुस्तकं बृहत् पुस्तकं चित्राणि कथा कविताः कक्षा कक्षापुस्तकालयः अथवा जनसंपर्क साधनानि पत्रिका समाचारपत्र लेखा श्रवणयंत्रम् इत्यादि इत्युक्ते बोधगम्य निवेश भाषा संपर्कस्य प्राथमिक अवस्थायां कर्तव्यं छात्रस्य बोध कश्चन विषय बोधगम्य निमित्तं वयं किं किं कर्तुं शक्नुमः एव। अर्थात् पुनश्चात्र वदति अस्मिन् कथे निम्नलिखिते समावेशः नास्ति इति सम्यक् विकल्पः कः नास्ति। पाठ्यपुस्तकमध्ये यदि वयं छात्रान् केवलं किं कुर्मः यदि सीमितः कुर्मः अत्रैव तेन छात्रस्य किं विषयबोधगमनं न भवति। अतः अस्माकं किं करणीयं बृहत् पुस्तकम् इत्युक्ते चित्राणि कथा कविता वक्तव्य तेन छात्रस्य विषय अधिगमनं भवति। कक्षा पुस्तकालय इत्युक्ते क्लास्रूम् लैब्ररी कर्तुं शक्नुमः तत्र पुस्तकानि व्यङ्गकथा इत्यादि भवितुम् अर्हति। जनसंपर्क साधनानि इत्युक्ते पत्रिका समाचारपत्रं लेखः श्रवणयंत्रं सीडी इत्यादि अपि कर्तुं शक्नुमः येनपि छात्राणां विकासः भवति। अतः सम्यक् विकल्पत्र किं भवति चतुर्थविकल्पः एव छात्राणां विषय अवगमनार्थं वयम् एतानि सर्वाणि व्यवहारं कर्तुं शक्नुमः एव। अस्तु परवर्ती प्रश्नः अस्ति कस्मिन् विज्ञाने स्वरयंत्रमुखं युवा ताल्वादीनां व्यवहारः दृश्यते वाक्यविज्ञाने ध्वनिविज्ञाने पदविज्ञाने अर्थविज्ञाने पश्यामः चेत् अत्र सम्यक् विकल्पः अस्ति ध्वनिविज्ञाने एव ध्वनिविज्ञाने एव किं भवति स्वरयंत्रमुख जिह्वा तालु इत्यादीनां व्यवहारविषये एव ज्ञानप्राप्तिः भवति एव। परवर्ती प्रश्नः अस्ति संस्कृतभाषायाः उत्पत्ति कुतः अभवत् यत् अस्माकं भाषापरिवारः अस्ति किल तस्मात् सम्पर्कात् एव प्रश्नः आगच्छति संस्कृतभाषायाः उत्पत्ति कुतः अभवत् काकेशीयपरिवारतः भारतीयभाषापरिवारतः द्राविडपरिवारतः चिनीपरिवारतः पश्यामः चेत् तत्र समुचित विकल्पः भवति एव भारतीय भारतीयभाषापरिवारतः भवति यतो हि भारतीयभाषापरिवारवर्गद्वयं भवति एकं भवति तत्र वक्तुं शक्नुमः एव शतं वर्गः केण्टं वर्गः इति केण्टं वर्गमध्ये एव जर्मनीभाषा इङ्ग्रजीभाषा तत्ते स्ताः भाषाः सन्ति किन्तु भारतीयभाषापरिवारस्य शतं वर्गे इति पश्यामः चेत् वयं तत्र भारती ईरानी शाखा इति आगच्छति तत्र आर्यभाषा एव संस्कृतभाषा अस्ति अतः सम्यक् विकल्पः भारतीयभाषापरिवारतः इति वक्तुं शक्नुमः एव। परवर्ती अस्ति कदा पठनाभ्यासः करणीयः पठनस्य अभ्यासः कदा करणीयम् अस्ति एव श्रवणाभ्यासात् परं श्रवणभाषणाभ्यां परं भाषणलेखनाभ्यां परं लेखनश्रवणाभ्यां परम् उपयुक्तेषु किमपि न। अत्र पश्यामः चेत् समुचित विकल्पः किं भवति पठनाभ्यासः कदा करणीयः श्रवणभाषणमिति समाप्तं चेत् भाषणं करणीयम् तदनु लेखनं करणीयं चत्वारः अस्माकं कौशलानि सन्ति श्रवणं भाषणं पठनं लेखनम् अतः भाषणं श्रवणं भाषणात् परमेव वयं पठनं कर्तुं शक्नुमः। कया पद्धत्या शीघ्रगत्या भाषायाम् अधिकारं सम्पादयितुं शक्यते परम्परागतपद्धत्या व्याकरण अनुवादपद्धत्या अन्वयपद्धत्या प्रत्यक्षपद्धत्या अत्र प्रश्नम् एकवारं पश्यन्तु भाषायाम् अधिकारम् इत्युक्ते भाषासम्पर्के ज्ञानं प्राप्तुं कया पद्धत्या शक्नुमः परम्परागत व्याकरण अनुवाद अन्वय प्रत्यक्ष पश्यामः चेत् तत्र समुचित विकल्पं भवति एव प्रत्यक्षपद्धतिद्वारा भाषायाम् अधिकारं वयं प्राप्तुं शक्नुमः एव विषयेषु यदि अधिकारं प्राप्तुम् इच्छामः तर्हि व्याकरण अनुवादपद्धति किन्तु भाषायां यदि अधिकारं प्राप्तुम् इच्छामः तर्हि तदर्थं भवति प्रत्यक्षपद्धति इति। परवक्ति प्रश्नः अस्ति अधस्तनेषु कः प्रत्यक्षपद्धत्या दोषः न भवति इति प्राथमिकस्तरे एषा उपयुक्ता पद्धतिः भवति एषा अध्यापकानां छात्राणां च कृते सरला भवति बुद्धिमत्ता छात्राणां कृते उपयुक्ता भवति अन्वय अनया
विस्तृत व्याकरणशास्त्रस्य नियमः स्पष्टीकर्तुं शक्यते। प्रत्यक्षपद्धत्ये एतेषु कः दोषः अस्ति इति अत्र प्रश्नं करोति एव। अथ ये खलु विकल्पाः सन्ति तेषु विकल्पेषु कः विकल्पः प्रत्यक्षपद्धत्या कश्चन दोषः अस्ति इति प्रश्नं करोति। समीचीनः विकल्पः किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। यतो हि पद्धतीनां सम्पर्के कदाचित् वयं स्वतन्त्रम् एकं वीडियो कुर्मः, तद् खलु वयं यदा OSSTD छात्राणां कृते कुर्मः तत्रैव पद्धतीनां सम्पर्के पुनश्चैकवारं विस्तृतरूपेण किञ्चित् आलोचनां कुर्मः। किन्तु तावत्पर्यन्तं भवन्तः वदन्तु प्रत्यक्षपद्धत्याम् एव दोषः कः अस्ति इति। सम्यक् अस्ति किम्? यदि दोषः नास्ति इति पश्यामः चेत् अत्र बुद्धिमता छात्राणां कृते उपयुक्ता अस्ति, एतत् सम्यक् अस्ति एव। किन्तु दोषः भवति इत्युक्ते पश्यामः चेत् दोषः इति न इति दोषः भवति इति पश्यामः चेत् प्राथमिकस्तरे एषः उपयुक्तः भवति, एषः दोषः एव। अत्र दोषः इति पश्यामः चेत् अत्र किं दोषरूपेण ग्रहीतुं शक्नुमः? अनया विस्तृतव्याकरणशास्त्रस्य नियमः स्पष्टीकर्तुं शक्यते, तदेव दोषः भवति। प्रत्यक्षपद्धत्या एतत् न सम्भवति एव। क्षम्यताम्, अत्र लेखनी एव न प्रचलति। अस्तु, अग्रे परवर्ती प्रश्नं पश्यन्तु। अवरोहपद्धत्या समीचीनः क्रमः कः? व्याकरणपाठने पद्धतिद्वयं प्रचलति, आरोहपद्धति अवरोहपद्धति। अवरोहपद्धत्यां कः समीचीनः क्रमः? नियमः, स्पष्टीकरणं, प्रयोगप्रदर्शनं, परीक्षणं। प्रयोगप्रदर्शनं, स्पष्टीकरणं, नियमः, परीक्षणं द्वितीयविकल्पः। तृतीयविकल्पः स्पष्टीकरणं, नियमः, प्रयोगप्रदर्शनं, परीक्षणम्, अथवा नियमः, प्रयोगप्रदर्शनं, परीक्षणं, स्पष्टीकरणं। पश्यामः चेत् अत्र समीचीनविकल्पः कः अस्ति इति एकवारं पश्यामः चेत् अत्र सम्यक् विकल्पः भवति। प्रारम्भिकसमये अवरोहपद्धत्यां किं भवति? नियमः आगच्छति एव। नियमः, अनन्तरं नियमस्य स्पष्टीकरणम्, अनन्तरम् उदाहरणम्, अन्ते परीक्षणं। परीक्षणं सर्वदा अन्ते एव आगच्छति। आरोहपद्धत्यां किं भवति? प्रारम्भिकसमये प्रयोगप्रदर्शनं भवति, अनन्तरं तस्य एव स्पष्टीकरणं, तदनन्तरं नियमः, अन्ते परीक्षणम् आगच्छति। अतः अत्र सम्यक् विकल्पः किम् अस्ति इत्युक्ते अवरोहपद्धत्या समीचीनः क्रमः नियमः, स्पष्टीकरणम्, उदाहरणम् अथवा प्रयोगप्रदर्शनम्, अन्ते अस्ति परीक्षणमेव। अतः सम्यक् विकल्पः अत्र भवति प्रथमः विकल्पः एव। मित्राणि, एतत् अद्यतनसत्रमासीत्। सत्रे तु वयं नैकेषु विषयेषु आलोचितवन्तः। अग्रे इतोपि नूतनान् विषयान् वयम् आलोचयामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, शुभरात्रिः।